स्वामिनः स्वस्ति मन्त्रार्थास्तत्यास्तहवलाः समृद्धाः सन्तु भवन्तो महान्तो नुगुण्ठन्तु देवदेवस्य भगवतो नारायणस्य श्रियःपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीश्रीनिवासस्वामिनः नित्यं पूर्णाराधनम् भूजाति भवन्तो महान्तो नुगुण्ठन्तु नित्योत्सवपक्षोत्सवमासोत्सवसंवत्सरोत्सवाः अहरः अभिवृद्धिप्रदो भूजाति भवन्तो महान्तो नुगुण्ठन्तु सादराराधनेन भगवान् सर्वात्मकः सुप्रीतस्तु प्रसन्नो वरदो भूत्वा सर्वेषां भक्तजनानां क्षेमस्थैर्यवीर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्धिप्रदो भूजाति भवन्तो महान्तो नुगुण्ठन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु राजा धार्मिको विजयी भवतु देशो